श्रीगुरुभ्यो नमः। श्रीमद्धनुमद्भीममध्वान्तर्गतरामकृष्णवेदव्यासात्मकलक्ष्मीहयग्रीवाय नमः। अथ श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये कर्णपातो नाम सप्तविंशोऽध्यायः। अथानुज्ञामुपादाय द्रौणेर्दुर्योधनो नृपः कर्णं सेनापतिं चक्रे सोगाद्युद्धाय दंशितः। तत्राभवद्युद्धमतीव दारुणं पाण्डोः सुतानां धृतराष्ट्रजैर्गजे। तत्रोदयाद्रिप्रतिमे प्रदृश्यते भीमो यथोद्यत्सवितातिनिर्मलः। तङ्कालयन्तं नृपतीन् क्षेमधूर्तिरभ्यागमत्तस्य गजं जघान च। तं वीर्यमत्तं प्रतिलभ्य भीमो निनाय मृत्योः सदनाय शीघ्रम्। निहत्य तं मारुतिरभ्यकृन्तच्छिरांसि यूनां परपक्षपातिनाम्। विक्षोभयामास च शत्रुसैन्यं सिंहो यथैव श्वसृगालयूथम्। संक्षोभ्यमाणं तदनीकमीक्ष्य द्रौणीरथेन प्रतिजग्मिवांस्तम्। तद्युद्धमासीदति घोरमद्भुतं पुरा यथा नास च कस्यचित् क्वचित्। दृष्ट्वैव तद्देव गन्धर्वविप्रा ऊचुर्ने दृग्दृष्टपूर्वं सुयुद्धम्। न चोत्तरं वापि भविष्यति दृक्कलाञ्च सर्वाणि न षोडशी मयुः। नैतादृशी ज्ञानसम्पद्बलं वा द्वयं कुतो वायुमृते शिवं तथा। द्वयोः समाहार इह द्वयोरपि ज्ञानस्य बाह्वोश्च बलस्य सूर्जितः। इतीर्यमाणे विबुधैर्नरोत्तमौ दिशः समस्ता गगनं च पत्रिभिः। निरन्तरं चक्रतुरुत्तमोजसौ दृष्ट्वैव तत्प्रीतिमगुर्महारथाः। शरासने मारुतिना निराकृते द्रौणिर्महास्त्राणि मुमोच तस्मिन्। तान्यस्त्रवर्यैर्बलवान् विस्मयः संशामयामास सुतोऽनिलस्य। पुनः शरैरेव परस्परं तावयुध्यतां चित्रमलं च सुष्ठु। तदा तु भीमस्य शरैर्भृशार्दितो द्रौणिः पपाताशु दृढं विचेतनः। भीमश्च विह्वलतनुः स तु किञ्चिदेव पूर्वं गते गुरुसुते प्रययौ क्षणेन। निर्धूतयुद्धश्रम आत्तधन्वा योद्धुं गजौघं प्रतिनादिताशः। तस्मिन् गजान् मर्दयति धार्तराष्ट्रो युधिष्ठिरम्। अगाद्युद्धाय तौ युद्धं राजानौ चक्रतुश्चिरम्। तत्र तं विरथं चक्रे सहसैव युधिष्ठिरः। स गदामाददे गुरुवीं तं भीमोऽभ्यपतद्गदी। तदैव कर्णनकुलौ भृशं बाणैरयुध्यताम्। नकुलं विरथं कृत्वा कर्णोऽथ प्रपलायिनम्। अनुद्रुत्य च वेगेन कण्ठे धनुरवासृजत्। उक्त्वा च परुषा वाचः कुन्त्या वचनगौरवात्। न जघानैव नकुलं विसृज्य च ययौ परान्। विन्दानुविन्दावथ कैकयौ रणे समासदत्सात्यकिरुग्रविक्रमः। तयोरमुष्याभवदुग्रवैशसं प्रवर्षतोरुत्तमसायकान् बहून्। ताभ्यान्निरुद्धः सहसा जहार तत्रानुविन्दस्य शिरोऽथ विन्दः। युयोधशैनेयमथारथावुभौ परस्परं चक्रतुरुत्तमाहवे। ततश्च चर्मासिधरौ प्रचेरतुष्येनौ यथाकाशतले कृतश्रमौ। निकृत्य चान्योन्यमुभौ च चर्मणि वरासिपाणियुगपत्समीयतुः। तत्रापहस्तेन शिरः सकुण्डलं जहारविन्दस्य मृधे स सात्यकिः। निहत्य तौ बन्धुजनैः सुपूजितो जगामशत्रूनपरान् प्रकम्पयन्। कृपमायान्तमीक्ष्यैव तपसा मां प्रपीडयेत्। इति मत्वा पार्षतस्तु भीमं शरणमेयिवान्। कर्णं समन्तात् प्रतिकालयन्तं वरूथिनीमिन्द्रसुतः समभ्ययात्। क्षणात्तमाजौ विरथं च चक्रे ततोपहारं स चकार चंवाः। जगादबाहुं प्रतिगृह्य पार्थो जिगायमामन्यमनस्कमाजौ। कामं रथो मे धनुरप्यभेद्यं दत्तं भृगूणामधिपेन दिव्यम्।
यन्तानताद्रं मम यादृशो हरिशल्यो यदि स्यात् त्वदरिन्निहन्याम् इतीरिते सौत्यकृते सशल्यं प्रोवाच सक्रुद्ध इवाभवत्तदा दुर्योधनो रथिनः सारथेस्तु व्यावर्णयन्नुत्तमतामशामयत् बुद्ध्या बलेन ज्ञानेन धैर्याद्यैरपि योधिकः रथिनः सारथिः स स्यादर्जुनस्य यथा हरिः यथा शिवस्य ब्रह्मा भूद्दहतस्त्रिपुरं पुरा इत्यादिवाक्यैः संशान्त इव शल्योऽस्य सारथिः बभूव तेन सहितः सेनां व्यूह्य रवेः सुतः गच्छन् युद्धाय दर्पेण प्राह यो मेऽर्जुनं पुमान् दर्शयेत्तस्य दास्यामि प्रीतो वित्तमनर्गलम् इति ब्रुवाणं बहुशः प्राह शल्यः प्रहस्य च निवातकवचा येन हता दग्धं च खाण्डवम् को नाम तञ्जयेन्मर्त्यो दृष्टो वापि स गोग्रहे काकगोमायुधर्मा त्वं हंससिंहोपमं रणे मा याहि पार्थं मा याहि हतोनेन यमक्षयम् इत्युक्तो रविजो मद्रान्नितरां पर्यकुत्सयत् शल्योऽपि सर्वदेशेषु नीचमध्योत्तमा नराः सन्तीत्युक्त्वास्य सारथ्यं चक्रे पार्थहितेप्सया कर्णोऽपि शल्यनियतेन रथेन पार्थसेनामवाप्य विदुधावशरैः समन्तात् संरक्षितो युधि सुयोधनगौतमाद्यैराचार्यजेन च महास्त्रविदां वरेण तं भीमपार्षतशिनिप्रवराभिगुप्ता सा पाण्डवेयपृतनाभिववर्षबाणैः तां सूर्यसूनुरथबाणवरैर्विदार्य सम्प्राद्रवच्छितशरैरपि धर्मसूनुम् दृष्ट्वैव मारुतिरमुं भृशमातुतोदुर्योधनं विरथकार्मुकमाशु कृत्वा तं प्राणसंशयगतं नृपतिन्निरीक्ष्य कर्णं जगादयुधिमद्रपतिः प्रदर्श्य यस्यार्थमेष समरस्त्वमियं च सेना तन्त्वं यमस्य सदनं प्रय्यासुमद्य भीमेन पीडितममुं परिपाहि शीघ्रं किन्ते युधिष्ठिरममुं हि मुधाभिपीड्य श्रुत्वास्य वाक्यमतिहाय युधिष्ठिरं तं कर्णो ययौ नृपतिरक्षणतत्परोलम् दृष्ट्वैव तं पवनसूनुरभित्वियाय क्रोधाद्दिधक्षुरिव कर्णममेयधामा राजावनाय शिनिपुङ्गवपार्षतौ च सन्दिश्य कर्णमभिगच्छत आसरूपम् अन्ते कृतान्तनरसिंहतनोर्यथैव विष्णोर्हरं ग्रसत आत्तसमस्तविश्वम् तद्वेगतः प्रतिचचालधरा समस्ता विद्राविता च सकला प्रतिवीरसेना वैकर्तनेन शरसञ्चयताडितः स बाणं च वज्रसदृशं प्रमुमोच तस्मिन् तेनाहतो मृतकवत्सपपातकर्णो भीमः क्षुरं च जगृहे भिययौ च पद्भ्याम् निन्दां हरेस्तु विदधाति परोक्षगोऽपि यस्तं प्रगृह्य करवाणि विजिह्वमेव एवं हि वायुतनयस्य सदा प्रतिज्ञा छेत्तुं सतेन रविजस्य ससारजिह्वाम् आयान्तमन्तिकममुं प्रसमीक्ष्य शल्यो नेत्याह हेतुभिरहो न मृषा प्रतिज्ञा कार्या त्वयैव पुरुहूतसुतस्य जिह्वां मातेन पातय मरुत्सुतसूतसूनोः इत्युक्त्वा प्रमुखात्तस्य रथेनैव तु मद्रराट् वैकर्तनमपोवाह सर्वलोकस्य पश्यतः जित्वा सूर्यसुतं भीमः कौरवाणामनीकिनीं सर्वां विद्रावयामास द्रौणिदुर्योधनावृताम् तदैव गुरुपुत्रो यात् पाण्डवानामनीकिनीं विमृद्य सकलां सेनां कृत्वा च विरथं नृपम् धृष्टद्युम्नं यमौ चैव सात्यकिं द्रौपदीसुतान् क्षणेन विरथीकृत्य सर्वांश्चक्रे निरायुधान् तान् भग्नदर्पान् रणतोपयातानन्वेव बाणावृतमन्तरिक्षम् कुर्वन्ययौ धर्मराजस्तमाह किन्न स्वधर्मे निरतान् विहंसि
क्षत्रियान् परधर्मस्थो मा हिंसीरिति चोदितः प्रहस्यतान् विहायैव ययौ यत्राच्युतार्जुनौ संशप्तकैस्तत्र संयुध्यमानं समाह्वयामास सुरेन्द्रसूनुम् सबाणयुक्तं भुजगेन्द्रकल्पमुन्नम्य बाहुं युधये सुशूरम् चोदयामास च हयान् कृष्णो द्रौणिरथं प्रति उभौ च तावस्त्रविदां प्रधानौ महाबलौ संयतिजातदर्पौ शरैः समस्ताः प्रदिशो दिशश्च द्रोणेन्द्रसूनूतिमिराः प्रचक्रतुः द्रौणिस्तदास्यन्दनवाजिरोमस्वरोमकूपध्वजकार्मुकेभ्यः शरानमोघान् सततं सृजानो बबन्धपार्थं शरपञ्जरेण तस्मिन्निबद्धे हरिरप्रमेयो विबोधयामास सुरेन्द्रसूनुम् आलिङ्गनेनास्य ददौ बलञ्च स उत्थितोऽस्त्राण्यमुचन्महान्ति निवार्यतानस्त्रवरैर्गुरोः सुतश्चिच्छेदचज्ञां युधिगाण्डिवस्य ववर्षपार्थञ्च शरैरथान्याज्यासीत्तया गाण्डिवं सोऽप्ययुक्त ततः शरेण कुपितः शितेन द्रौणिसारथेः शिरोजहार कौन्तेयः सारथ्यं सोऽकरोत्स्वयम् शरान् विसृजता तेन सारथ्यमपि कुर्वता शरकूटेन पार्थः स पुनर्बद्धो द्विजन्मना पुनरालिङ्ग्य कृष्णस्तमधाच्छत्रुविघातकम् बलमस्मिंस्ततः पार्थ उत्तस्थौ शरचापभृत् ववर्ष च शरान् भूयो द्रोणपुत्रेरिमर्दनः पुनस्तस्य तुतोदज्यान् द्रौणिः सन्धायतां पुनः पार्थो द्रोणसुतस्याश्वरश्मींश्चिच्छेदसायकैः विरश्मयो हयाद्रौणेः पुनः पार्थशराहताः अपोहुर्दूरमेवास्मात् सोऽपि सन्धायतान् पुनः चिन्तयामास नैतस्मादधिकं शक्यतेऽर्जुने सारथित्वात् केशवस्य ध्वजस्थत्वाद्धनूमतः गाण्डिवत्वात् कार्मुकस्य चेषुध्यो रक्षयत्वतः अवध्यत्वात् तथाश्वानामभेद्यत्वाद्रथस्य च अतो योद्धुं समर्थोऽपि नाद्ययामि धनञ्जयम् एवं समत्वा प्रविवेशसेनां पाण्डोः सुतानामथ तं समभ्ययात् पाण्ड्यस्तयोराससुयुद्धमद्भुतं प्रवर्षतोः सायकपूगमुग्रम् अष्टावष्टशतान्यूहुः शकटानि यदायुधम् अह्नस्तदष्टभागेन द्रौणिश्चिच्छेद तत्र हि अथ तं विरथं कृत्वा छित्त्वा कार्मुकमाहवे सकुण्डलं शिरो द्रौणिर्जहार मुकुटोज्ज्वलम् अथ विद्रावयामास पृतनां पाण्डवीं शरैः तदा जघानपार्थोऽपि दण्डधाराख्यमागधम् विद्राव्यमाणां पृतनान् निरीक्ष्य गुरोः सुतेनाभ्यगमत्वरावान् धृष्टद्युम्नस्तं सऊचे सुपापं हनिष्ये त्वामद्य युद्धे गुरुघ्नम् इत्युक्तो दर्शयामास पार्षतः खड्गमुत्तमम् अयं तव पितुर्हन्ता वदिष्यति तवोत्तरम् इत्युक्त्वा धनुरादाय ववर्ष च शरान् बहून् तयोः समभवद्युद्धं तुमुलं रोमहर्षणम् तत्र तं पार्षतं द्रौणिः क्षणेन विरथायुधम् कृत्वान्ताय शरांस्तीक्ष्णान् मुमोचन च तस्य ते त्वचञ्च चिच्छिदुर्द्रौणिः खड्गहस्तोऽभिजग्मिवान् खड्गेन सोऽस्त्रशस्त्रैरप्यनिर्भिन्नत्वचं तदा आकृष्यमाणं पार्षतं तं दृष्ट्वा कृष्णप्रचोदितः पार्थो भीमश्चोभयतः शरैरभिविजघ्नतुः सताभ्यां वज्रसमितैः शरैरभिहतो भृशम् विसृज्य पार्षतं स्वीयमारुरोहरथं पुनः जगाम च ततोऽन्यत्र पाञ्चाल्योऽपि रथं पुनः आरुह्यान्यं स्वात्तधन्वा कृतवर्माणमभ्ययात् तयोरासीत् सुतुमुलं
युद्धमद्भुतदर्शनम् तत्र नातिप्रयत्नेन पाञ्चाल्यो विरथायुधम् चकारकृतवर्माणं तमपोवाह गौतमः तत्र नातिप्रयत्नेन तेन तौ विरथीकृतौ स्वयं युधिष्ठिरो राजा तदा तं समवारयत् व्यश्वसूतध्वजं चक्रे तञ्च दुर्योधनो रणे अथागतं सूर्यसुतं पुनश्च जगाम भीमो रभसो रथेन दुर्योधनं चास्य समक्षमेव चकारवीरो विरथं क्षणेन यथैव कर्णावरजौ पुरैव निशायुद्धे कर्णपुरः प्रपातितौ हतं समीक्ष्यैव विकर्तनात्मजः क्रोधान्वितो भीमसेनं विहाय ययौ प्रमृद्यैव चमूं युधिष्ठिरं रथे परे स्वश्वयुते व्यवस्थितम् न्यवारयेतां शिनिपुत्रपार्षतौ कृष्णासुताः सोमकसङ्घयुक्ताः सतान् समस्तान् विरथान् विधाय युधिष्ठिरं प्रापयुतं यमाभ्याम् निहत्य सोऽश्वान् युधिधर्मसूनोर्निरायुधौ तौ च यमौ चकार तानेकयानोपगतान् पुनश्च ममर्दबाणैश्च वचोभिरुग्रैः तदैव मोक्षाय नृपस्य भीमो दुर्योधनं विरथं संविधाय विव्याधमर्मस्वति तीक्ष्णसायकैस्तन्दर्शयामास रवेः सुताय शल्यस्तदा धर्मसुतं विहाय कर्णो ययौ तत्र युधिष्ठिरोऽपि गत्वा शनैः शिबिरं तत्र शिष्ये कर्णो यदा राजगर्धी जगाम द्रौणिः कृपश्चात्र तदैव जग्मतुस्तदा भीमो द्रौणिकर्णौ जगाम कृपो नृपं रथमारोपयच्च विद्धं शरैर्भीमबाहुप्रमुक्तैः नृपं समादाय कृपेपयाते भीमार्दितौ द्रौणिकर्णौ शरौघैः विहाय तं जग्मतुः सोमकानाञ्चमूं शरौघैरभिपातयन्तौ अथात्र राजानमचक्षमाणो धनञ्जयो वासुदेवप्रणुन्नः अभ्याययौ पार्षतस्वान् तु सेनां कर्णाहतां वीक्ष्य कुरून् पीडयत् न्यवारयत् समायातं कपिप्रवरकेतनम् द्रौणिर्दुःशासनश्चैव धृष्टद्युम्नमवारयत् उभावति रथौ तौ तु शस्त्रास्त्रैरभ्यवर्षताम् दुःशासनः पार्षतश्च कुर्वन्तौ बाणजन्तमः तत्र दुःशासनेनाजौ स्तम्भितो द्रुपदात्मजः यतमानोऽपि निर्यत्नः कृतो युद्धे निरायुधः तदा भवद्युद्धमतीव दारुणं द्रौणेस्तनूजेन तु वज्रपाणेः तत्रापि बद्धः शरपञ्जरेण पार्थोपनुत्तापि च गाण्डिवज्या पार्थोऽथ कृष्णैधितबाहुवीर्यो निहत्य सूतं गुरुपुत्रकस्य छित्त्वा च रश्मीं स्तुरगानमुष्य विद्रावयामास शरैः सुदूरम् अतीत्यपुत्रं तु गुरोः समागते पार्थे कर्णो द्रावयामास सेनाम् पाण्डोः सुतानां शरवर्षधारो दुर्योधनश्चानुययौ तमेव कर्णमायान्तमालोक्य द्रावयन्तन्निजाञ्चमूम् धनुरन्यत्समादाय धृष्टद्युम्नोऽन्यवारयत् तयोरासीन्महद्युद्धं चिरं सममविश्रमम् तदैव सात्यकिर्वीरो दुर्योधनमवारयत् निवारितः सात्यकिनारणे दुर्योधनो नृपः निहत्य सात्यके रश्वान् द्रौपदेश्चापमच्छिनत् तदन्तरैव कर्णोऽपि पार्षताश्वानपातयत् तयोर्विरथयोरेव भग्नं तत्पाण्डवं बलं स्वकीयं बहुधा विभिन्नं समीक्ष्य भीमो मृगराजकेतुः कृत्वा धराकम्पकमुग्रनादं रणेभ्ययात् कौरवराजसैन्यम् नादेन बाणैश्च वृकोदरेण भग्नं तदा कौरवसैन्यमाशु दिशो विदुद्रावसुयोधनोऽपि कृतो रणे तेन विवाहनायुधः दृष्ट्वैव तत्पाण्डवानां च सेना समावृत्ता क्षिप्रमवार्य विक्रमा तया पुनः कौरवाणां बलं तद्भग्नं दूराद्दूरतरं प्रदुद्रुवे
हन्यमानन्दिशो यातं पाञ्चालैर्भीमसंश्रयात् दुर्योधनबलं दृष्ट्वा जज्वालाधिरथिः क्रुधा सोमोघं रामदैवत्यमस्त्रं भार्गवसंज्ञितं सर्वास्त्रनाशकं दिव्यमप्रतिद्वन्द्वमाददे तच्च भीमपुरोगेषु सैन्येष्वमुचदुल्बणं तदस्त्रं वर्जयामास भीमं रामप्रसादतः अन्ये तु दुद्रुवुः केचिच्छिष्टाः प्रापुर्यमक्षयम् न ह्यस्त्रं द्रावमाणांस्तद्धन्ति तेन सपार्षताः पलायनेनोर्वरिता अर्जुनोऽप्यस्त्रमुद्यतम् वीक्ष्य प्रत्यस्त्रहीनं तदप्राप्यैव रवेः सुतम् वासुदेवमिदं प्राह वर्जयित्वैव सूतजम् अन्यत्र यामि नैवास्मादस्त्राज्जीवनमन्यथा इत्यूचिवांसं पार्थन्तं कृष्णो प्राप्यैव सूतजम् अन्येनैव पथा भीमं प्रापयामास विश्वकृत् तत्रार्जुनो वदद्भीमं याहि द्रष्टुं युधिष्ठिरम् प्रवृत्तिं विद्धि भूपस्य मां तु संशप्तकायुधे आह्वयन्ति हतोच्छेषास्तानहं यामि तद्युधे इत्यूचिवांसं तमुवाच भीमो जानन् स्वबाह्वोर्बलमप्रमेयम् संशप्तकान् सूतजं कौरवांश्च योत्स्येऽहमेकस्त्वमुपैहि भूपम् त्यक्त्वा रणन्नाहमितो व्रजेयन्न मां वदेत् कश्चन युद्धभीतम् इति ब्रुवाणन्तमनन्तशक्तिः प्रीतः कृष्णः प्रशशंसाधिकेष्टम् ययौ युधिष्ठिरं द्रष्टुं शिबिरं सार्जुनो हरिः दृष्ट्वा तौ नृपतिः कर्णं हतं मत्वा शशंसः अभिवाद्य हनिष्यामीत्युक्तः पार्थेन सक्रुधा भृशं विनिन्द्य बीभत्सुमाह कृष्णाय गाण्डीवम् देहि पुत्रं स राधाया हनिष्यति न संशयः अथवा भीम एवैनन्निवृत्ते त्वयि पातयेत् त्वं तु कुन्त्या वृथा सूतः क्लीबो मिथ्या प्रतिश्रवः अहं हि सूतपुत्रेण क्लिष्टो मारुतितेजसा जीवामीत्यग्रजेनोक्त उद्बबर्हासिमुत्तमम् वासुदेवस्तदाहेदं किमेतदिति सर्ववित् तमाह गाण्डिवं दातुं यवदेत्तद्वधो मया प्रतिज्ञातस्ततो हन्मे नृपमित्याहतं हरिः सत्यस्य वचनं श्रेयो सत्यज्ञानं तु दुष्करम् यत्सतां हितमत्यन्तं तत्सत्यमिति निश्चयः धर्मस्य वचनं श्रेयो धर्मज्ञानं तु दुष्करम् यः सतां धारको नित्यं स धर्म इति निश्चयः कौशिकाख्यो ब्राह्मणो हि लीनं ग्रामजनं क्वचित् तस्करेष्वभिधायैव निरयं प्रत्यपद्यत कश्चिद्व्याधो मृगं हत्वा मातापितृनिमित्ततः भक्षार्थमभ्यगात् स्वर्गमसुरोऽसौ मृगो यतः उपद्रवाय लोकस्य तपश्चरति दुर्मतिः तस्मात् सद्धारको धर्म इति कृत्वा विनिश्चयम् मा नृपञ्जहि सत्यान् त्वं कुरु वाचं तिरस्कुरु इत्युक्तो बहुधा निन्दत्क्रोधादेवार्जुनो नृपम् त्वन्नृशंसो कृतघ्नश्च निर्वीर्यः परुषं वदः त्वत्तः सुखं नास्ति किञ्चिन्न मां गर्हितुमर्हसि भीमो मां गर्हितुं योग्यो यो ह्यस्माकं सदा गतिः यो युध्यते सर्ववीरैरद्यापि त्वं तु निन्दकः इत्याद्युक्त्वात्मनाशाय विकोशं कृतवानसिम् पुनः कृष्णेन पृष्टः स स्वाभिप्रायमुवाच सः तच्छ्रुत्वा गर्हयित्वैनं पुनराह जनार्दनः मतिपूर्वं देहहानात् पापं महदवाप्यते धर्मार्थकाममोक्षाणां साधनं देहतोऽस्ति यत् अतो मा त्यज देहं तु कुरु चात्मप्रशंसनम्
वधो गुरूणां त्वङ्कारः स्वप्रशंसैव चात्मनः इत्युक्तः स त्वहङ्काराच्छशंसस्व गुणानलम् गुरुनिन्दात्मपूजा च न धर्माय भवेत् क्वचित् तथाप्यर्जुनहार्दं तत् सम्प्रकाश्य जनार्दनः तस्य लज्जां समुत्पाद्य नाशयित्वा च तं मदम् नाहं वेद परं धर्मं कृष्ण एव गतिर्मम इति भावं समुत्पाद्य दोषान्नाशयितुं हरिः कारयामास तत्सर्वमर्जुनेन जगत्पतिः वनं वा विफलो यामीत्युक्त्वोत्तस्थौ स्वतल्पलतः तं वासुदेवः प्रतिगृह्य हेतुमुक्त्वा सर्वं शमयामास नेता पार्थश्च भूपस्य पपातपादयोः क्षमापयन्सोऽपि सुप्रीतिमाप तौ भ्रातरौ वासुदेवप्रसादान्महापदो मुक्तिमाप्यातिहृष्टौ भक्त्या समस्ताधिपतिं शशंसतुस्त्वया समः को नु हरे हितो नः ततः प्रणम्य बीभत्सुरग्रजं परिरम्भितः तेनाभिनन्दितः प्रीत्या चाशीर्भिः प्रययौ युधे व्यञ्जयामास धैर्यं च तस्यासीत्तेन सुस्थिरम् भीमस्तदा शत्रुबलं समस्तं विद्रावयामास जघानचाजौ वीरान् रणायाभिमुखान् स्वयन्त्राकुर्वंश्च वार्तां रममाण एव तदा स दत्तं शकुनिः स सैन्यो दुर्योधनस्यावरजैरुपेतः तं भीमसेनो विरथन्निरायुधं विधाय बाणैर्भुवि च न्यपातयत् न जघ्निवांस्तं सहदेवभागं प्रकल्पितं स्वेन तदाक्षगोष्ठ्या तं मूर्च्छितं श्वासमात्रावशिष्टं दुर्योधनस्वरथेनापनिन्ये तदार्जुनं वासुदेवं च दृष्ट्वा प्रीतः श्रुत्वा धर्मराजप्रवृत्तिं पुनश्च निघ्नन्तमरिप्रवीरान् विद्रावयन्तं च निजां वरूथिनीं ससारदुःशासन आत्तधन्वा भीमोऽपि तं सिंह इवाभिपेदिवान् तं रूक्षवाचो मुहुरर्पयन्तं विधाय भीमो विरथं क्षणेन प्रगृह्य भूमौ विनिपात्य वक्षो विदारयामास गदाप्रहारतः आक्रम्य कण्ठं च पदोदरेस्य निविश्य पश्यन्मुखमात्तरोषः विकोशमाकाशनिभं विधाय महासिमस्योरसि सञ्चखान कृत्वास्य वक्षश्चुरुसत्तटाकं पपौनिकामन्तुषितो मृतोपमम् तच्छोणिताम्भो भ्रमदक्षमेनं संस्मारयामास पुरा कृतानि वाक्सायकांश्चास्य पुरा समर्पितान् संस्मारयामास पुनः पुनर्भृशम् दन्तान्तरन्न प्रविवेश तस्य रक्तं ह्यपेयं पुरुषस्य जानतः तथापि शत्रुप्रतिभीषणाय पपाविवास्वाद्य पुनः पुनर्भृशम् स्मरन् नृसिंहं भगवन्तमीश्वरं समन्युसूक्तं च ददर्श भक्त्या ते मन्यो इत्यतो नारसिंहं सोमं तस्मै चार्पयच्छोणिताख्यम् युद्धाख्ययज्ञे सोमबुद्ध्यारिवक्ष इहेति साम्ना गदया विभिन्दन् उवाच वाचं पुरुषप्रवीरः सत्यां प्रतिज्ञां लोकमध्ये विधाय याः सपतयस्ता अपतयो हि जाता या सापतिः सा सपतिश्च जाता पश्यन्तु चित्रां परमस्य शक्तिं ये वैतिलाः षण्ढतिला बभूवुः येनं गृहीतं हि मया यदीह कश्चित् पुमान् मोचयतु स्ववीर्यात् इति ब्रुवाणः पुनरेव रक्तं पपौ सुधान् देववरो यथा दिवि पुनश्च स प्राणममुं विसृज्य नदन्ननर्तारिबले निरायुधः प्रत्यनृत्यन् पुरा येऽस्मान् पुनर्गौरिति गौरिति तान् वयं प्रतिनृत्यामः पुनर्गौरिति गौरिति इति ब्रुवन् नृत्यमानोरिमध्य आस्फोटयञ्छत्रुगणानजोहवीत् शशाक च द्रष्टुममुन्न कश्चिद्वैकर्तनद्रौणिषु योधनादिषु भयाच्च कर्णस्य पपातकार्मुकन्निमीलयामास तदाक्षिणी च सम्बोधितो मद्रराजेन युद्धे स्थितः कथञ्चित् स तु पार्थभागः
द्रौणिर्विहायैनमपाजगामदूरं तदा भीमसेनो जगाद पीतः सोमो युद्धयज्ञे मयाद्यवध्यः पशुर्मे हरये सुयोधनः इति ब्रुवन्मृतमृत्सृज्य शत्रुन् दुर्योधनं चाशुरुषाभिदुद्रुवे आयान्तमीक्ष्यैव तमुग्रपौरुषं दुद्रावभीतः स सुयोधनो भृशम् बलद्वयं चापययौ विहाय भयाद् भीमं कृष्णपार्थौ विनैव आयोधनं शून्यमभून्मुहूर्तं ननर्त भीमो व्याघ्रपदेन हर्षात् संकल्प्य शत्रून् गोवदेवाजिमध्ये शार्दूलवत्तच्चरितं निशाम्य जहास कृष्णश्च धनञ्जयश्च शशंसतुश्चैनमतिप्रहृष्टौ यदा सरङ्गः पवमानसूनुना शून्यः कृतस्तत्र मुहूर्तमात्रात् दुर्योधनस्यावरजाः शरौघैरविवृशन् भीममुदारसत्वम् तान्मारुतिर्बाणवरैर्निकृत्य शीर्षान् यमायानयदाशु वीरः तस्मिन् दिने 20 धार्तराष्ट्रा हतास्तदन्ये समरात् प्रदुद्रुवुः कर्माण्यनन्यौपयिकानि भीमे कुर्वत्येवं भीतभीतेरिसङ्घे निमीलिताक्षे च भयेन कर्णे कर्णात्मजो नकुलं प्रत्यधावत् माद्रीसुतो वृषसेनं शरौघैरवारयत्तं विरथं चकार कर्णात्मजः सोऽप्यसि चर्मपाणिस्तस्यानुगांस्त्रिसहस्रं जघान कर्णात्मजस्तस्य सञ्छिद्य चर्म भीमार्जुनादीनपि बाणसङ्घैः अविवृषत्तस्य पार्थः शरेण ग्रीवा बाहूरून् युगपच्चकर्त एकेन बाणेन सुते हते स्वे वैकर्तनो वासविमभ्यधावत् तयोरभूद्वैरथयुद्धमद्भुतं सर्वास्त्रविद्वरयोरुग्ररूपम् पक्षग्रहास्तत्र सुरासुरास्तयोरन्ये च जीवा गगनं समाश्रिताः महान् विवादोऽप्यभवत्तयोः कृते तदा गिरीशो वददब्जयोनिम् तदा विनाशो जगतां महान् स्यात्तेनानयोः सममेवास्तु युद्धम् इतीरिते वासवः पद्मयोनिं जगादकृष्णो यत्र जयश्च तत्र कामो न कृष्णस्य मृषा भवेद्धि कामोऽस्य पार्थस्य जयं प्रदातुम् इत्यूचिवान् वासवः फल्गुनस्य जयोस्तु कर्णस्य वधस्तथेति उक्त्वा न मत्कञ्जभवस्तथेति प्राहासुरान् देवताश्चाबभाषे न कर्णार्जुनयोरर्थे विरोधं कुरुत क्वचित् भीमदुर्योधनार्थे वा पश्यन्त्वेव च सङ्गरम् इत्युक्ते शान्तिमापन्ना ददृशुः सङ्गरन्तयोः ववर्षतुस्तौ च महास्त्रशस्त्रैर्भीमो रथस्थो वरजञ्जुगोप शैनेयपाञ्चालमुखाश्च पार्थमावार्यतस्थुः प्रसभन्नदन्तः दुर्योधनो द्रौणिमुखाश्च कर्णं ररक्षुरावार्य तदा स युद्धम् तत्रार्जुनं बाणवरैः स कर्णः सम्मर्दयामास विशेषयन् रणे कृष्णोऽपि तं बोधयामास संयन्नरावेशं व्यञ्जयन् भूय एव समृद्धवीर्यः स तदा धनञ्जयः सुयोधनद्रौणिकृपान् स भोजान् साकञ्च बाणैर्विरथांश्चकार विव्याधतानप्यरिहासु पुङ्खैः अमानुषं तत्पार्थस्य दृष्ट्वा कर्मगुरोः सुतः गृहीत्वा पाणिना पाणिन् दुर्योधनमभाषत दृष्टं हि भीमस्य बलं त्वयाद्य तथैव पार्थस्य यथा जिता वयम् अलं विरोधेन समेत्य पाण्डवैः प्रशाधिराज्यं च मया समेतः धनञ्जयस्तिष्ठति वारितो मया जनार्दनो नैव विरोधमिच्छति बुकोदरस्तद्वचने स्थितः सदा युधिष्ठिरः शान्तमनास्तथा यमौ हितार्थमेतत्तव वाक्यमीरितं गृहाण मे नैव भयादुदीरितम् अहं ह्यवध्यो मम चैव मातुलो न शङ्कितुं मे वचनं त्वमर्हसि इतीरितः प्राह सुयोधनस्तं दुःशासनस्याद्य पपौ हि शोणितम् शार्दूलचेष्टामकरोच्च भीमो न मे कथञ्चित्तदनेन सन्धिः
महास्त्रशस्त्रवर्षेण चक्रतुः खन्निरन्तरम् आग्नेयवारुणैन्द्रादीन्येतान्यन्योन्यमृत्यवे ब्रह्मास्त्रमप्युभौ तत्र प्रयुज्यानदतां रणे अन्योन्यास्त्रप्रतिघातं कृत्वोभौ च विरेजतुः क्रमेण वृद्धोरुबलेन तत्र सुरेन्द्रपुत्रेण विरोचनात्मजः निराकृतो नागमयं शरोत्तमं ब्रह्मास्त्रयुक्तं विससर्जवासवौ तं वासुदेवो रथमानमय्यमोघं चकारार्जुनतः किरीटम् चूर्णीकृतं तेन सुरेन्द्रसूनोर्दिव्यं ययौ बाणगतश्च नागः नमिते वासुदेवेन रथे पञ्चाङ्गुलं भुवि अपाङ्गदेशमुद्दिश्य मुक्ते नागे किरीटिनः भन्त्वा किरीटं वियति गच्छति प्रभुणोदितः बाणैस्तक्षकपुत्रं तं वासविः पूर्ववैरिणम् हत्वा निपातयामास भूमौ कर्णस्य पश्यतः ब्रह्मास्त्रस्यातिवेगित्वं प्राप्तं कर्णेन भार्गवात् पुनश्च पार्थेन महास्त्रयुद्धं प्रकुर्वतः सूर्यसुतस्य चक्रम् रथस्य भूमिर्ग्रसति स्म शापादस्त्राणि दिव्यानि च विस्मृतिं ययुः उद्धर्तुकामो रथचक्रमेव पार्थं ययाचे वसरं प्रदातुम् नेत्याह कृष्णोऽञ्जलिकं सुघोरं त्रिनेत्रदत्तं जगृहे च पार्थः सत्येन धर्मेण च सन्नियोज्यो मुमोच कर्णस्य वधाय बाणम् चिच्छेदतेनैव च तस्य शीर्षं सन्धित्सतो बाणवरं सुघोरम् अपराह्णे पराह्णस्य सूर्यजस्येन्द्रसूनुना छिन्नमञ्जलिकेनाजौ सोत्सेधमपतच्छिरः तस्मिन् हते दीनमुखः सुयोधनो ययौ समाहृत्य बलं सशल्यः युधिष्ठिरः कर्णवधं निशम्य तदा समागत्य ददर्श तत्तनुम् शशंस कृष्णं च धनञ्जयं च भीमं च येन्येऽपि युधिप्रवीराः गत्वा च ते शिबिरं मोदमाना ऊषुः सकृष्णास्तदनुव्रताः सदा इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये कर्णपातो नाम सप्तविंशोऽध्यायः। श्रीमध्वेषार्पणमस्तु।